श्रौत्रार्हन्ति चणिर्महर्षिभिर्हर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृतिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गाथापाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 36 पाठः गतपाठः प्रवृत्तः। अस्मिन् 36 पाठे तत्र सर्वादौ अस्माभिः सासहि वावहि चाचलि पापतीनामुपसङ्ख्यानम् इति वार्तिकस्थानाम् उदाहरणानां किं किं निपातितम् इति दृष्टम्। तत्र यान्तेभ्यः सहत्यादिभ्यः किकिनौ पतेर्नीगभावश्च निपात्यते इति तत्र उक्तम्। ततः स्वपितृशोर्नजिङ् इति सूत्रं पठितम्। स्वप्नक् तृष्णक् तृष्णजौ तृष्णजः इत्यादीनि रूपाणि तच्छीलादिषु कर्तृषु अर्थेषु पठितानि। ततः दृशेश्चेति वाच्यम् इति काशिकायाम् उक्तं। तत्र दर्शणक् दर्शणजौ दर्शणजः इत्यादीन्यपि रूपाणि भवन्ति इत्युक्तम्। ततः श्रुवन्द्योरारुः इति सूत्रं पठितम्। आरुः इति प्रत्ययः एतेन पठितः। शरारुः वन्दारुः इति रूपद्वयं साधितं। ततः भ्रियः क्रुक्लुकनौ इति सूत्रं पठितं। भीधातोः एतौ प्रत्ययौ भवतः भीरुः भीलुकः। ततश्च कृकन्नपि वाच्यः इति वार्तिकं पठितं। भीरुकः इत्यपि अत्र रूपान्तरं समाने एव अर्थे भवति। ततः स्थेषभासपिसकसो वरच् इति अग्रिमं सूत्रं पठितं। वर्च् प्रत्ययविधायकं स्थादिभ्यः धातुभ्यः अयं वर्च् प्रत्ययः भवति। स्थावरः ईश्वरः भास्वरः पेस्वरः कस्वरः इत्यादीनि उदाहरणानि दृष्टानि। ततः यश्च ञङः इति अग्रिमं सूत्रं पठितं। यातेर्ञन्तात् वर्च् स्यात् इति सूत्रस्य अर्थः दृष्टः। अतो लोपः तस्य अचः परस्मिन् इति स्थानेवद्भावे प्राप्ते न पदान्त इति सूत्रेण यलोपं प्रति स्थानेवद्भाव निषेधात् लोपो विरोलिति यकारलोपः। ततः अल्लोपस्य स्थानिवत्वमाश्रित्य आतो लोपे प्राप्ते वरे लुप्तन्न स्थानिवत् ततः यायावरः इति प्रयोगः सिद्ध्यति इति तत्र अस्माभिः पठितम्। ततः तच्छीलादिषु अर्थेषु क्विप् प्रत्ययविधायकं सूत्रद्वयम् अस्माभिः पठितम्। आदौ तत्र भ्राजभासध्रुविद्युतोर्जिप्रूजूरावस्तुवः क्विप् इति। अत्र परिगणितेभ्यः धातुभ्यः क्विप् इति प्रत्ययः भवति इति अर्थः। विभ्राट् इति उदाहरणं। ततः भासः भासौ धूः धुरौ विद्युत् ऊर्क् पूः पुरौ इत्यादीनि उदाहरणानि दृष्टानि। तत्र उक्तम् अग्रिमसूत्रात् दृशि ग्रहणस्य अपकर्षणं क्रियते। अतः विशिष्टः सिद्धान्तः तत्र उक्तः यत् दृशिग्रहणस्य अपि अपकर्षात् जवतेर्दीर्घः जूः जुवौ जुवः ग्रावशब्दस्य धातुना समासः सूत्रे निपात्यते। ततः क्विप् ग्रावस्तुतु इति सिद्ध्यति। ततः अन्येभ्योऽपि दृश्यते इति सूत्रं पठितं। कः दृश्यते? क्विप् नाम गतसूत्रे येन परिगणिताः तद्भिन्नेभ्यः अपि क्विप् प्रत्ययः दृश्यते इति।
क्विप् छित् भित् इत्यादीनि तत्र उदाहरणानि दृष्टानि। ततः उक्तं यत् दृशिग्रहणं विध्यन्तरोपसङ्ग्रहार्थं क्वचित् दीर्घः, क्वचित् सम्प्रसारणं, क्वचित् द्वे, क्वचित् ह्रस्वः, तथा च वार्तिकं। नाम दृशिग्रहणेन एव एतानि विध्यन्तराणि अत्र ज्ञाप्यन्ते। ततः क्विवचि प्रच्छ्यायतस्तु प्रूजुषीणां दीर्घसम्प्रसारणं च इति पठितं। क्विवचि इत्यादिना उणादिसूत्रेण केषाञ्चन सिद्धे तच्छीलादौ तृणाबाधा मा भूतिति वार्तिके ग्रहणम्। वक्तीति वाक्, पृच्छतीति प्राट्, आयतं स्तौति आयतस्तूः, कटं प्रवते कटप्रूः, जुरुक्तः नाम धातुः, श्रयति नाम पूर्वमुक्तः इति, श्रयति हरिं श्रीः। ततः वार्तिकं पठितं। द्युतिगमे जुहोतीनां द्वे वाच्ये अभ्याससंज्ञा दिद्युत् जगत्। ततः जुहोतेर्दीर्घश्च जुहूः। ततः दृभये अस्य ह्रस्वश्च इति वार्तिकमपि पठितं। दीर्यति ददृत् ध्यायते सम्प्रसारणं च धीः इति इमानि रूपाणि सविस्तरम् अस्माभिः पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं प्रवृत्ताः। दृशिग्रहणादिति अन्येभ्यो दृश्यते इत्यत्र इत्यर्थः। ततश्च अभ्यासकार्यं हलादिशेषादीति भावः। विद्युदिति द्युतिसाप्योः इति सम्प्रसारणं, जगदिति गमेः क्विप्, गमः कौ इति मलोपे तुक्, जुहोतेर्दीर्घश्च, वार्तिकमिदं चात् क्विद्युत्वे ह्रस्वश्चेति, वार्तिकमिदं ददृदिति ह्रस्वे कृते तुक्, ध्यायतेरिति, वार्तिकमिदं चात् क्विप् धीरिति, ध्यै धातोः क्विप् सम्प्रसारणे पूर्वरूपे हलः इति दीर्घ इति भावः। अत्र ध्यायते सम्प्रसारणं च इत्युणादिषु पठितत्वात् वार्तिकं मास्त्वित्याहुः। वस्तुतस्तु उणादिसूत्राणि न पाणिनीयानि, किन्तु ऋष्यन्तरप्रणीतानीति वक्ष्यते। अतो न पौनरुक्त्यशङ्का नाम पौनरुक्त्यस्य शङ्का अतः नास्ति इति। एतावत्पर्यन्तं व्याख्याभागञ्च वयं गते पाठे पठितवन्तः। अयम् अस्मत्क्रमे 36 पाठः पूर्वकृदन्तप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् पूर्वकृदन्तप्रकरणस्यास्य तत्र 37 पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना पठनीयं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते। भुवः संज्ञान्तरयोः। समीचीनं। तत्र भुवः इति पञ्चम्यन्तं, संज्ञान्तरयोः। तत्र संज्ञा च अन्तरा च, संज्ञान्तरे तयोः, संज्ञान्तरयोः प्रकृते सप्तमी विभक्तेः द्विवचनान्तं भवति। धात्वादयः अधिकाराः नाम धातोः इत्यादयः अधिकाराः अनुवर्तन्ते। भ्राजभासधुर्विद्युतोर्जे प्रूजुग्रावस्तुवः क्विपित्यतः क्विपित्यनुवर्तते। ततः इदानीं तच्छीलादयः अर्थाः अत्र नानुवर्तन्ते। अतः आक्वेस्तच्छील इति सूत्रम् अभिव्याप्य इत्युक्तं खलु। व्याख्याता कृते संज्ञायाम् उदाहरति इति। पूर्वमुक्तवान् क्विविति शेषः संज्ञान्तरयोरेवेति नियमार्थं सूत्रं, नाम संज्ञान्तरयोः अर्थयोः गम्यमानयोः।
संज्ञायामुदाहरति मित्रभूर्नामेति। मूले पश्यन्तु, मित्रभूर्नाम कश्चित्, तर्हि प्रकृते तद् मित्रपूर्वकात् भूधातोः क्विप् प्रत्ययः भवति, तावदेव। विभक्तिकार्ये कृते मित्रभूः, मित्रभुवौ, मित्रभुवः इत्यादीनि रूपाणि भवन्ति। एवं खलु। ततः अन्तरे उदाहरति। अन्तर इति शब्दः तत्र विवक्षितः वर्तते। अन्तर नाम मध्यस्थः। तत्र धनिकाधर्मणयोः यस्तिष्ठति विश्वासार्थं सः प्रतिभूः। धनिक आधर्मणयोः, एवं खलु। नाम धनिकः अस्ति, सः अधमर्णस्य कृते ऋणं ददाति। तर्हि तत्र उच्यते धनिकाधमर्णयोः, नाम धनिकस्य अधमर्णस्य च अन्तरे, नाम मध्ये यः तिष्ठति। अन्तरशब्दः मध्यवाचकः। अत्र विग्रहवेलायां मया अन्तरा इत्युक्तं, प्रायः अन्तर् इति अकारान्तमपि अस्ति। अकारान्तमत्र ग्राह्यं, यतः अन्तरे उदाहरति इति व्याख्यात्र उक्तं, मध्यार्थकः अन्तर् इति शब्दः। तर्हि धनिके अधमर्णे च, नाम यस्मै ऋणं दीयते सः अधमर्णः भवति। यस्तिष्ठति विश्वासार्थं, नाम आं दत्तम् इति विश्वासार्थं, पश्चात् अधमर्णः कदाचित् स्वीकृत्य मास्तु इति वदति, तर्हि तदा सः प्रमाणं भवति, तत्र प्रत्यक्षप्रमाणम्। आम्, अस्य पुरतः दत्तमासीत्, पृच्छतु एतम् अतः अधुना प्रत्यर्पय इति। एतादृशविश्वासार्थं सः प्रतिभूः भवति। प्रति उपसर्गपूर्वकात् भूधातोः क्विपि सति प्रतिभू इति रूपं सिद्ध्यति। व्याख्याता कथयति यावद्द्रव्यभाविन्यः संज्ञाः, धनिकाधर्म, प्रायः धनिक इति। प्रतिभूशब्दस्तु सत्येव पुरुषे कदाचिन्न भवति। ऋणे प्रतिदत्ते सति प्रतिभाव्यस्य निवृत्तेः। एतं विषयं, नाम व्याख्यात्र अत्र पङ्क्तिद्वयं यदुक्तं विस्तृतं विवरणं अप्रदायैव, अथवा सरलं विवरणं प्रदायैव, तद् तत्त्वबोधिनीं वीक्ष्य वयम् इतोपि तत्र अवगन्तुं शक्नुमः। तत्र पश्यन्तु किं कथयति। धनिकेत्यादि मूले उदाहरणं तु अवगतं किल। ततः कथयति तेन ग्रामयोः अन्तरे यस्तिष्ठति तत्र नेति भावः, तत्र न भवति। एतच्च दृशिग्रहणानुवृत्त्या लभ्यते। इतः सर्वमपि एषा वस्तुतः इमाः पङ्क्तयः तत्त्वबोधिनीकारस्य काशिकाग्रन्थस्य पदमञ्जरी इति व्याख्यानात् स्वीकृताः वर्तन्ते। ततः यथावत् एषः गृहीतवान् अस्ति। भाष्ये इदं सूत्रं व्याख्यातं न दृश्यते, परन्तु तत् पदमञ्जर्यां जिनेन्द्रसरस्वतिना रचिता, नैव, आम् आम्, हरदत्तेन रचिता पदमञ्जरी, तत्र एषा इमाः पङ्क्तयः इतः वर्तन्ते, साक्षात् ततः उद्धृताः वर्तन्ते। इतस्ततः भेदः नास्ति यदि भवन्तः पदमञ्जरीं पश्यन्ति। अस्तु, परन्तु अत्र सरलतया अवगम्यते। पश्यन्तु, एतच्च दृशिग्रहणानुवृत्त्या लभ्यते। अस्तु, अग्रे अस्ति विचारः। ननु एवं प्रतिभूशब्दः प्रतिदत्ते सति प्रतिभाव्य, क्षन्तव्यं तत्त्वबोधिनी, प्रतिभूशब्दः संज्ञेति फलितं। तत्र संज्ञायाम् इत्येव सिद्धं किमन्तरग्रहणेन, एवं खलु। नाम उभयोः मध्ये यः तिष्ठति सः प्रतिभूः इति भवति, तर्हि संज्ञा सिद्धः खलु। अतः अन्तरग्रहणं किमर्थं सूत्रे कर्तव्यं। भुवः संज्ञा,
भुवः संज्ञायाम् इत्येव खलु वक्तव्यम् इति चेत् अग्रे कथयति अत्राहुः किं कथयति यावद्द्रव्यभाविन्यः संज्ञाः नाम यावत्पर्यन्तं तत्र द्रव्यस्य दानादानादिकं भवति तावत्पर्यन्तमेव तस्य तत्र संज्ञात्वं तिष्ठति खलु। प्रतिभूशब्दस्तु सत्येव तस्मिन् ऋणप्रदानेन निवर्तते इति उभयोर्भेदः इति। नाम यदा तु सः ऋणं प्रत्यर्पयति यः स्वीकृतवान् भवति एवं खलु, तदा तु सः प्रतिभूः न भवति खलु, तदा तु सा संज्ञा निवृत्ता। अतः तत्र संज्ञात्वं न भवति इति वक्तव्यं। संज्ञा चेत् सर्वदा संज्ञा तिष्ठत्येव। इदानीं मित्रभूर्नाम कश्चित्, सः मित्रभूः इत्येव भवति, कदापि सः नामान्तरं न गृह्णाति, तस्य प्रसिद्धं नाम एकमेव भवति। अतः प्रकृते एवं भेदः वर्तते। एतदर्थं नाम तस्य प्रतिभूः इत्येतस्य संज्ञात्वं न तिष्ठति ऋणे प्रत्यर्पिते, अतः अत्र अन्तराग्रहणं कृतं वर्तते इति काशिकायाः पङ्क्तयः तत्त्वोधिनिकारेण यथावदत्र लिखिताः वर्तन्ते, कदाचित् प्रौढमनोरमाकारेणापि लिखिताः स्युः, द्रष्टव्या प्रौढमनोरमा अपि। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति च विप्रसम्भ्यः, मूले पश्यामः चेत् विप्रसम्भ्योड्वसंज्ञायाम् इति दृश्यते सूत्रम्। तत्र विप्रसम्भ्यः इति पञ्चम्यन्तं भवति, अपि च डु इति विधीयमानं प्रथमान्तं भवति। डु इति लुप्तप्रथमाकं पदं भवति। व्याख्याता कथयति डु असंज्ञायामिति छेदः, स एतस्माद् उपरि अस्य उपरि अनुस्वारः स्थापनीयः। अस्तु, तत्र असंज्ञायाम् इति तत्र सप्तमी विभक्तिः भवति। तत्र प्रकृते धातोः प्रत्ययः परश्च एते अधिकाराः लभ्यन्ते। तच्छीलादयः तु आक्वे स्थिल् इत्यत्रैव निवृत्ताः अर्थः, क्विबपि निवृत्तः अस्ति। कः अर्थः मूले पश्यन्तु, एभ्यः भुवः डुः स्यात् न तु संज्ञायाम्। सम्यक्, संज्ञायां गम्यमानायां तु न भवति अयं डुः, कर्तृडुः। सम्यक्, ततः गतसूत्रात् भुवः संज्ञान्तरयोः इत्यतः भुवः इति तु अनुवर्तते, तत्तु अत्र द्रष्टव्यम्। विभुः इति विभुर्व्यापकः, व्याख्याता कथयति डित्तु सामर्थ्यात् अभस्यापि डेर्लोपः। नाम विभुसर्गपूर्वकात् भूधातोः डु प्रत्ययः डोः उ अवशिष्यते, विभा उ, ततः डित्तु सामर्थ्यात् अभस्यापि डेर्लोपे सति विभु उ विभु विभक्तिकार्ये कृते विभुः इति रूपं सिद्धं भवति। प्रौसर्गात् भूधातोः प्रभुः, मूले पश्यन्तु प्रभुः स्वामी। सम्यक्, ततः अग्रे सम्भुर्जनिता, व्याख्याता सम्भवति उत्पादयति सम्भुः, तदा जनितेति। कथयति मितद्वादिभ्यः, तत्र अस्तु तत्तु वार्तिकमस्ति, परन्तु सम्भुर्जनित नाम समुपसर्गपूर्वकात् भूधातोः डु प्रत्यये इदं सिद्धम्। अग्रे
उक्तं संज्ञायां तु विभूर्नाम कश्चित्, तत्र तु क्विबेव गतसूत्रेण इति भावः। समीचीनम्। इदानीम् अग्रे वार्तिकमत्र पठामः। मितद्रुवादिभ्य इति मूले पश्यन्तु। मितद्रुवादिभ्य उपसङ्ख्यानम्। सम्यक्। तत्र मितद्रुवादयः ये शब्दाः तेषाम् उपसङ्ख्यानं कर्तव्यम्। व्याख्याता कथयति मितद्रुवादि सिद्ध्यर्थं डुप्रत्ययस्य उपसङ्ख्यानमित्यर्थः। तत्र उदाह्रियते मितं द्रवतीति मितद्रुः इति इत्यस्ति। तत्र मित उपपदे सति द्रु धातुः तु प्रकृते द्राकुत्सायाङ्गतौ इति अस्ति खलु। तत्र द्रु इति गत्यर्थकोऽपि वर्तते, द्राकुत्सायाङ्गतौ इत्यपि वर्तते। यदि द्राधातुः स्वीकृतः तर्हि तस्य आकारस्य टिलोपत्वेन डित्तुसामर्थ्यादपस्यापि टेर्लोपः मितद्रुः इति सेत्स्यति। यदि गत्यर्थकः स्वीकृतः तदापि उकारस्य टेर्लोपः भविष्यति, मितद्रुः इति सेत्स्यति। एवं खलु। द्रुगत्यर्थकः एव अत्र स्वीकर्तुम् उचितः। ततः शम्भुः शन् सुखं भवति उत्पादयति इत्यर्थः। शम् उपपदत्वात् कल्याणवाचकात् शम् इति अव्ययपूर्वपदकत्वात् भूधातोः डुप् प्रत्ययः डित्वात् उ इत्येतस्य लोपः भवति। एवं खलु। ततः तदेव उपपादयति नाम भवति इत्येतस्य अर्थः उक्तः खलु, उत्पादयति। अयमर्थः कुतः लभ्यते कथयति अन्तर्भाववितरणेऽर्थोऽत्र भवतिः नाम भूधातुः भवतिः इति ष्टिपानिर्देशः अस्ति मूले। भूधातुः अत्र अन्तर्भाववितरणेऽर्थः वर्तते इति भावः। एवं खलु। अतः अत्र केचन शब्दाः नाम शतद्रुः इत्यपि अस्ति खलु। शत उपपदे द्रुधातोः डुप् प्रत्यये। अतः मितद्रुवादिगणे एते शब्दाः पठ्यन्ते। मितद्रु शतद्रु शम्भु एते डुप् प्रत्ययान्ताः सिद्ध्यन्ति इति भावः। वार्तिकमिदं प्रवृत्तं। ततः अग्रिमं सूत्रं भवति अत्र धः कर्मणि ष्ट्रन् इति। ष्ट्रन् प्रत्यये विधायकं धाः इति पञ्चम्यन्तं भवति। तदेव व्याख्याता कथयति धेटः कृतात्वस्य धायश्च धः। धेटः धेट् इत्येतस्य धे इत्येतस्य एकारस्य स्थाने आत्वानन्तरं धा इति अवशिष्यते, अथवा दुधायधारणपोषणयोः इति धातोः वा अत्र धा इति स्वीकर्तव्यम्। ततः कथयति ध इति पञ्चम्यन्तं। तदा अस्तु कर्मणि इति सप्तम्यन्तं ष्ट्रन् इति प्रथमान्तं। समीचीनम्। तत्र तदा धेट् इत्यादि मूले सूत्रार्थः द्रष्टव्यः। धेटः धायश्च कर्मण्यर्थे ष्ट्रन् स्यात्। सम्यक्। कर्तरि कृत् इति विहितं खलु, परन्तु तथा न, कर्मण्यर्थे। सम्यक्। शो ङीषर्थः, ष्ट्रनि षकारः ङीषर्थः वर्तते इति भावः। व्याख्याता कथयति षकारात् तकारस्य ष्टुत्वसम्पन्नटकारस्य निर्देशः। अस्तु तत्र इत्येव अवशिष्यते इति भावः। कथयति शस्य इति संज्ञायां लोपे सति ष्टुत्वसम्पन्नस्य टस्य निवृत्तिः।
तदाह धात्री इत्यादि खलु। धात्री जनन्यामलकी वसुमत्युपमातृषु इति। तत्र प्रयोगः नाम धात्री इति साधितः वर्तते। तत्र धेट्वा धावा ततः ष्ट्रन् तस्य त्र इति अवशिष्यते। षकारस्य इति संज्ञा भवति, नकारस्यापि इति संज्ञा भवति। षकारस्य निवृत्तौ तत्र टकारोऽपि न तिष्ठति, निमित्तापाये नैमित्तिकस्याप्यपायः इति कारणात् धात्रा ष्ट्रन् षित् वर्तते, अतः षिदन्तत्वात् षिद्गौरादिभ्यश्च इत्यनेन ङीष् भवति इति धात्री इति रूपं सिद्धं भवति। धात्री आमलकी वसुमती उपमाता। धात्री जनन्यामलकी वसुमती उपमातृषु। नाम धात्री इति शब्दतः जनन्यादिषु अर्थेषु प्रयुज्यते इति भावः। जननी आमलकी वसुमती उपमाता इति कोशवाक्यमेव अत्र प्रदत्तं वर्तते उदाहरणत्वेन। ततः अस्मिन् सूत्रे एतावानेव विशेषः प्रवृत्तः। अग्रिमं सूत्रं पठामः। व्याख्याता कथयति दाम्नी। सूत्रं पश्यामः मूले। दाम्नी शसयूयुजस्तु तुदसीसि च मिह पतद्दशनः करणे इत्यस्ति। तत्र दाम्नी शसयूयुजस्तु तुदसीसि च मिह पतद्दशनः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। करणे इति सप्तम्यन्तं भवति। प्रथमे पदे समाहारद्वन्द्वः भवति। व्याख्याता कथयति दाप् नी शस यु युज स्तु तुद सि सि च मिह पत दश नः येषां त्रयोदशानां द्वन्द्वः। सम्यक् कथयति दापलवने इत्यस्य पकारस्य स्थाने यरोनासिकनुनासिको वा इति कृतमकारस्य निर्देशः। अत्र शसेः पतेश्च त्रप्रत्यये इटमाशङ्क्याः। अस्तु अस्तु, तत्तु अग्रे आगमिष्यति, परन्तु तत्र सूत्रस्य अर्थः द्रष्टव्यः। नाम तद् दाबादिभ्यः एतेभ्यः दाप् लवने इति भवति खलु इत्युक्तं, तस्य दाति दातः दान्ति इत्यादीनि रूपाणि भवन्ति। सम्यक्। अतः अस्तु, तर्हि सूत्रार्थः कः? मूले उक्तं खलु दाबादेः ष्ट्रन् स्यात्। गतसूत्रात् धक्रमणे ष्ट्रन् इत्यतः ष्ट्रन् इति स्वीक्रियते। परन्तु करणे अर्थे कर्तृकृत् इति सामान्येन उक्तं खलु, अयं ष्ट्रन् तु करणार्थे भवति। पूर्वं तु कर्मण्यर्थे ष्ट्रन् विहितः, अयं करणार्थे भवति इति भावः। सम्यक्। तर्हि तत्र उदाह्रियते। प्रथमं दान्त्यनेन दात्रं, दाति दातः दान्ति इत्युक्तं खलु। लुग्विकरणः अयं दापधातुः, न अर्थात् आदादिकः। समीचीनं। नेत्रम् अग्रे धातुः कः? नी इति वर्तते। मानव नीयते अनेन। पूर्वं किमुक्तं? दान्ति अनेन इति दात्रं, नीयते अनेन इति नेत्रं। नेत्रमपि करणभूतं भवति। नेत्रमेव अस्मान् सर्वत्र नयति, अन्यथा कथं गन्तुं शक्नुमः? मार्गः यदा दृष्टः भवति सम्यक्। शस् अस्ति खलु अग्रे, तत्र कथयति व्याख्याता। अत्र शसेः पतेश्च, शसः अनन्तरं पतधातुः तु अग्रे अस्ति, परन्तु विशेषः नाम इदानीं नी धातोः अनन्तरं शसधातुः उपस्थितः इति कृत्वा इदानीं तत्र
इट् सम्बद्धं नाम इण् निषेधविधायकं सूत्रं पठ्यते। तत्र कथयति व्याख्याता, अत्र शसेः पतेश्च त्रप्रत्यये इटमाशङ्क्याः तीतूत्रता सूत्रं पठामः। इणनिषेधविधायकं मूले तीतूत्रतथ सीसु सरकसेषु च इत्यस्ति। तीतूत्रतथ सीसु सरकसेषु इति सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं। च इति अव्ययपदं। व्याख्याता कथयति, तीतूत्रतथ सीसु सरकस कति सन्ति? तीतूत्रतथ सीसु सरकस दश। ओहो, व्याख्याता कथयन् अस्ति खलु, येषां दशानां द्वन्द्वः। सम्यक्। अत्र सरेत्येकं, सर इति अस्ति खलु, तितन्तिः स्त्रियाम् इति क्तिन्। एकमेकम् उदाहरणम् अत्र कथयन् अस्ति वा इति। ति इत्येतस्य उदाहरणं व्याख्याता कथयन् अस्ति। अपि च प्रकृते सूत्रार्थः द्रष्टव्यः खलु, तदर्थं नेडुवशीकृति इत्यतः न इट् अपि च कृति इत्यपि अनुवर्तनीयं। व्याख्याता मूले सूत्रार्थं कथयति, येषां द्वन्द्वानां कृतप्रत्ययानाम् इण् न स्यात् इति। एते कृतप्रत्ययाः परिगणिताः सन्ति अत्र सर्वेपि। ति, तु, त्र, त, थ, सि, सु, सर। सम्यक्। अपि च क, एतेषां यदि नाम इडागमः प्राप्तः भवति, सः न भवति तर्हि। सम्यक्। तर्हि तत्र व्याख्याता कथयति, अत्र सरेत्येकं नाम सर इति एकः प्रत्ययः अस्ति, अन्ये तु सर्वेपि पृथक् पृथक् वर्तन्ते इति भावः इति व्याख्यातुः तत्र अभिप्रायः। तत्र सरन् इति औणादिकः प्रत्ययः भवति, अग्रे वक्ष्यते, अचिरेण वक्ष्यते। अस्तु, क्रमशः व्याख्याता अत्रैव उदाहरणानि कथयन् अस्ति। ति अर्थात् ति इति कृतप्रत्ययसम्बद्धम् उदाहरणमत्र कथयामि। तन्तिः स्त्रियाम् इति, तन्तिः स्त्रियाम् इति नाम तनधातोः क्तिन् प्रत्यये स्त्रियाम् इत्यनेन क्तिन् भवति। क्तिन् पश्यन्तु, क्तिनः ति इति अवशिष्यते खलु, अतः इडागमः प्राप्तः एतेन निषिध्यते वा नाम आर्धधातुकस्य इत्यनेन। ततः तु सक्तुः इति कथयति, तनिगमि इत्यादिना तु प्रत्ययः। सम्यक्। अतः अपि च अयं तु प्रत्ययः औणादिकः। तर्हि प्रकृतेपि सक्तु अत्रापि इडागमः प्राप्तः, परन्तु सः न भवति। धातुः तु अत्र द्रष्टव्यः। स च सेचने इति तत्र धातुः भवति, कुत्वेन चकारस्य ककारः श्रूयते। सम्यक्। ति तु त अस्ति खलु अग्रे, तत्र कथयति व्याख्याता, ति तु त्र आदौ अस्ति एवं। शस्त्रं तत्तु अत्र उदाहरिष्यते मूले एव। पत्रं शसधातोः पतधातोः ष्ट्रनि, तत्र ष्ट्रनः त्रन् इति अवशिष्यते। आर्धधातुकस्य डबलाद इत्यनेन इडागमः प्राप्तः भवति, परन्तु सः न भवति। तद्मूले उदाहरणं यदस्ति तदेव। शस्त्रं पत्रं दाम्नि इति त्रप्रत्ययः, नाम तदेव सूत्रं दाम्नि शसयुयुज इत्यादि तप्रत्ययः, यः प्रकृते अस्माभिः पठ्यमानः एव वर्तते। परन्तु व्याख्याता तीतुत्र इति सूत्रक्रमानुसारेण उदाहरणानि कथयन् अस्ति। मूलमपि द्रक्ष्यामः, कदाचित् मूलस्थ उदाहरणानि एव व्याख्यात्रापि अग्रे उच्चेरन्। त अग्रे कथयति, त हस्तः औणादिकः तप्रत्ययः।
सर्वेषु तप्रत्ययेषु परतः तु इदं न प्रवर्तते। एवं खलु। अन्यथा पठितः इत्यादिषु अपि निषेधः खलु स्यात्। क्तप्रत्यये तु हसितमित्येव नाम नाम अत्र सानुबन्धकस्य ग्रहणं न कृतं खलु। त इत्येव उक्तं। क्तप्रत्यये तु इडागमः भवत्येव इति भावः। थ एवं खलु। त्र एतदनन्तरं त्र एतदनन्तरं त एतस्य उदाहरणानि दर्शयामि। थ इति अस्ति। ति तु त्र त थ कुष्ठं कथयति औणादिकः क्थप्रत्ययः तस्य थ अवशिष्यते। अत्र इडागमः न भवति। धातुः कु भवति। अग्रे सि कथयति कुक्षिः औणादिकः क्सि प्रत्ययः। एवं खलु। तत्र कुशनिष्कर्ष इति धातोः क्सि प्रत्ययः भवति। षडः कः सि कुक् सि षत्वादिकं कृत्वा कुक्षिः इति जायते। सि अनन्तरमस्ति सूत्रे सु इक्षुः औणादिकः क्सप्रत्ययः इण् धातोः। अग्रे अस्ति सर सूत्रे तत्र उदाहरति व्याख्याता अक्षरम् अशेः सरन् एवं खलु। षकारस्य षत्वं तस्य नाम व्रश्च भ्रश्च इत्यादिना तस्य कत्वं षडः कः सि ततः सरन् इति सकारस्य षत्वम् अक्षर। अग्रे अस्ति सूत्रे क शल् कः शलेः कः औणादिकः एव स्यात्। स वत्सः वदेः सः प्रायः शलेः कः वदेः सः इति औणादिकानि सूत्राणि एव स्युः। सम्यक्। तर्हि अत्रापि कप्रत्ययपरतः सप्रत्ययपरतः इडागमः न भवति इति भावः। समीचीनम्। इदानीं प्रकृतसूत्रे नाम तीतुत्रथ इति तु पठितं। दाम्नि शसु युयुज इति सूत्रे ये धातवः सन्ति तान् धातून् पुरस्कृत्य अत्रत्यानि उदाहरणानि वदामः। अत्रत्यानि नाम तत्र ष्ट्रन् प्रत्ययान्तानि उदाहरणानि। शस्त्रम् इति साधितं व्याख्यात्र उक्तमासीत् दाम्नि शस इत्यादिना ट्रन् प्रत्ययः ष्ट्रन् प्रत्ययः भवति इति भावः। योत्रं दाम्नि शस यु इति धातुः अस्ति खलु। अत्र युमिश्रणे इति धातुः भवति। तस्मात् ष्ट्रनि लघुपदगुणे च सति इडागमस्तु न भवति। तितुत्राथः इत्यादिना तत्र निषेधः। परन्तु व्याख्यात्रा सूत्रस्य आरम्भः कथं कृतः शसेः पतेश्च त्रप्रत्यये इडागमम् आशङ्क्याः इति। सः धातुः सेट् चेदेव अयं निषेधः अत्र शङ्कनीयः। तर्हि युमिश्रणाविषणयोः इत्यपि सेडेव खलु। परन्तु युबन्धने एवं सः अनिट् अस्ति। अतः अस्य सूत्रस्य अपेक्षा नास्ति। तस्य तु प्रकारान्तरेणैव इट् निवृत्तः भवति। अनिट् अस्ति नाम एकाचोपदेशेन दात्तादित्यादिकं पुरस्कृत्य। योक्त्रम् एवं खलु। युजिर् योगे इति धातुः भवति। दाम्निशस् इत्यादिना ष्ट्रन् भवति। तत्र एकाच उपदेशेन दात्तादित्यनेन एव बलादिलक्षणस्य इटः निषेधः भवति। कुत्वं भवति जकारस्य स्थाने लघुपदगुणादिकं सर्वं द्रष्टव्यं। योक्त्रा विभक्तिकार्ये योक्त्रम् इति रूपं सिद्धं भवति। स्तोत्रं ष्टुञ् स्तुतौ इति धातुः भवति। ष्टुत्र अतः धातोः गुणः भवति एकाच उपदेशेन दात्तादित्यनेन इडागमः निवृत्तः भवति। स्तोत्र एवं खलु। विभक्तिकार्ये कृते स्तोत्रम् इति सिद्ध्यति। अग्रिमः कः धातुः अस्ति सूत्रे तुद तोत्रम्। तत्र
तुद धातोः दाम्निशस्य योजितेन ष्ट्रन् प्रत्ययः वलादिलक्षणः इट् प्राप्तः एकाच उपदेशनदाता इत्यनेन निषेधः। सम्यक्। अत्र वस्तुतः तकारद्वयं योजनीयं तोत्रम् इत्यत्र, यतः धातोः अपि एकः दकारः अस्ति खलु। अतः तस्य चर्त्वेन तकारः जायते, तोत्रम् तोत्रम् इति भवति। एवम् अग्रे धातुः वर्तते सि इति धातुः, शीयबन्धने, एवं खलु। एवं धात्वादेशः सः इति भवति। त्र ततः तस्य गुणः सार्वधातुकारधातुः इत्यनेन सेत्र वलादिलक्षणः इट् यः प्राप्तः तस्य तु निवृत्तिः एकाच उपदेशेन दातात् इत्यनेन एव भवति। अग्रे अस्ति सिच् अर्थात् शिचक्षरणे इति धातुः भवति, शोपदेशः सोऽपि। सिच् त्र लघुपदगुणः, से चित्र कुत्वेन जकारस्य ककारः सेक्त्र विभक्तिकार्ये सेक्त्रम् इति सिद्ध्यति। मेढ्रम् इत्यत्र व्याख्याता कथ्यते। मेढ्रम् इति मिहसेचने त्रः ढत्व धत्व ष्टुत्व ढलोपः अर्थात् होढः झषस्तथोर्धोधः ष्टुनाष्टुः ढोढे लोपः इत्यादिकं भवति। मिह लघुपदगुणः तु अत्रापि भवति। पत्रं पत्ल् इति धातोः गत्यर्थकात् त्रप्रत्यये सति तीतुत्रातात्थः सेषु सर्गसेषु च इत्यनेन सूत्रेण इटः निषेधः उच्यते। अतः तत्र पत् त्र तकारद्वयस्य श्रवणं भवति। पत्र विभक्तिकार्ये कृते पत्रम् इति रूपं सिद्धं भवति। समीचीनं। ततः दंष्ट्रा दशधातुः अस्ति खलु। दंशधातोः त्रः इति कथ्यते। ङित् प्रत्ययाभावान् न लोपो न ष्ट्रन् कित् नास्ति खलु इति कृत्वा प्रकृते अनितां हलोदायाः ङिति इत्यनेन लोपः न भवति इति भावः। दंश् त्रन् तन्न दंशसंज्ञसंज्ञांशपि व्याख्यातकथनेऽस्ति पश्यन्तु। सूत्रे दशेति शपानिर्देशात् दंशसंज्ञसंज्ञांशपि इति न लोपः। कस्मिन् विषये इदमुच्यते? दश इत्यत्रैव वा? एवं खलु। व्याख्यात्रा अत्र पक्षद्वयं चर्च्यमानमस्ति वा इति भाति। पूर्वं किम् उक्तवान्? ङित् प्रत्ययाभावान् न लोपो न। अग्रे किं कथयति? सूत्रे दशिति शपानिर्देशात् दंशसंज्ञसंज्ञांशपि इति न लोपः भवति इति भावः। तथा चेत् दष्टा इति स्यात् खलु। अग्रे किं कथयति? न लोपनिर्देशात् क्वचिद् अन्यस्मिन्नपि प्रत्यये अङ्कित्यपि न लोपः इति दशानादन्ताः इत्याहुः। नाम दशाना इत्येतस्य प्रयोगाय अत्र एवं रीत्या युक्तिम् आश्रयन्ते केचन इति भावः। सम्यक्। दंष्ट्रा इत्यत्र वस्तुतः नाम तदेव न लोपाभावपक्षः यः अत्र, यद्यपि मूले तु न लोपाभावयुक्तमेव रूपं दृश्यमानं वर्तते। तत्र दंशधातोः ष्ट्रन् तस्य तत्र त्र इति अवशिष्यते। दंशत्र व्रश्च सृजिमृजिराजभ्राजच्छांशः इत्यनेन सूत्रेण षत्वं दंशत्र। इदानीं ष्टुत्वेन त्र इत्येतस्य तकारस्य टकारः भवति। दंश्
ट्रा एवं खलु। अपि च प्रकृतिप्रत्ययः कः? न न न, सत्यं दंष्ट्रा इत्येव नाम त्रिजन्तं तु इदं नास्ति, इदं स्त्रियाम् उदाहृतं वर्तते। अजादित्वात् अजाद्यतष्टाप् इत्यनेन नाम प्रकृते षिद्गौरादिभ्यश्च इत्यनेन यद्यपि ङीष् प्राप्तः भवति, परन्तु अस्य नाम अजादिगणे पाठसामर्थ्यात् प्रकृते टाप् भवति, सवर्णदीर्घे सति दंष्ट्रा इति, ततः सुप्रत्यये सति विभक्तिकार्ये च कृते सति दंष्ट्रा इति स्त्रियां रूपं सिद्धं भवति। पुल्लिङ्गे चेत् तर्हि तु दंष्ट्रः इति स्यात्, एवं खलु। इति अत्र विशेषः। अस्तु, इदानीम् अग्रिमं सूत्रं पश्यामः। एतत् सूत्रगतः नैव, अन्यद् उदाहरणमस्ति खलु एकमन्तिमं, नध्रीति, नः इति धातुः अस्ति खलु, तद्विषये इदमुच्यते। णः बन्धने इति वा धातुः, सत्यं णोपदेशः, तस्य नः इति अवशिष्यते। व्याख्याता कथयति नह्यते अनया इति, सर्वत्र करणार्थः एव इति विग्रहः। तर्हि नः धातोः ष्ट्रन्, तस्य त्र इति अवशिष्यते, नः त्र। तदेव अत्रापि ढत्तो धत्वष्टुत्व ढलोपाः, तथा वा नैव, नः व्याख्याता किं कथयन्नस्ति अग्रे, चर्मरज्जुः नः बन्धने त्रः नहोधः, एवमेवमेवं झषस्तथोर्धोधः इति तस्य धः षित्वात् ङीप्, एवं खलु। नाम तत्र नः त्र इत्यवस्थायां नहोधः इत्यनेन सूत्रेण हकारस्य स्थाने धकारादेशः, एवं होढः इति प्राप्तं भवति, परन्तु तत् प्रबाध्यः तत् प्रवर्तते, धकारादेशः। का स्थितिः जाता? नधः, ततः झषस्तथोर्धोधः। सम्यक्। एतेन सूत्रेण एवं नाम धकारादेशः भवति त्रन् इत्येतस्य तकारस्य, अतः नधधृ इति जातं खलु। अधुना झराञ्जर्जसि इत्यनेन पूर्वधकारस्य दकारः नधृ। इदानीं प्रकृते स्त्रीत्वविवक्षायां षित्वात् षिद्गौरादिभ्यश्च इत्यनेन ङीषि नध्री विभक्तिकार्ये कृते, नाम सुप्रत्यये हल्ङ्यादिना तस्य लोपे च कृते नध्री इति रूपं सिद्धं भवति। सम्यक्। इति एतावान् विशेषः एतत् सूत्रद्वयगतः भवति। किं सूत्रद्वयं? दाम्निशसयुयुज् इति तितुत्रतथ इति च। एतत् दाम्निशसि इति व्याजेन तितुत्रथ इति सूत्रमपि व्याख्यायाम् अस्माभिः समग्रं पठितं। समीचीनम्। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति, तत्र व्याख्याता तु कथयन्नस्ति, मूलेपि अस्ति व्याख्यायामपि अस्ति अग्रिमं सूत्रं, हलसूकरयोः पुवः इत्यस्ति। तत्र हलसूकरयोः इति सप्तम्यन्तं, सप्तमी विभक्तेः द्विवचनान्तं भवति। पुवः इति पञ्चम्यन्तं भवति, पू इति एतस्य धातोः अनुकृतस्य शब्दस्य। प्रकृते अपि ष्ट्रनः एव प्रसङ्गः। धः कर्मणि ष्ट्रन् इत्यतः ष्ट्रन् इति अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। ततः
अत्र सूत्रार्थः द्रष्टव्यः। पूङ् पूयोः करणे ष्ट्रन् स्यात्। तत्र दाम्नीषसु युयुज इत्यतः करणे इत्येतस्यापि अत्र अनुवर्तनं भवति इत्यपि ज्ञेयम्। व्याख्याता तत्र कथयति पोत्रमिति। नैव, तत्तु अन्यः विषयः। अयमेव विषयः। तत्र पश्यन्तु, उदाहरणमिदमेव मूले उक्तं खलु, तच्चेत्करणं हलसूकरयोरवयवः। अहो, समग्रः सूत्रार्थः द्रष्टव्यः। किं पूङ् पूयोः करणे ष्ट्रन् स्यात् तच्चेत्करणं हलसूकरयोः अवयवः इति। हलसूकरयोः अवयवविशेषत्वेन तिष्ठेत तत्करणम् इति भावः। एवं तर्हि एतादृश अवयवार्थः अत्र षष्ठ्या ग्राह्यः वा इति हलसूकरयोः इत्यत्र। अस्तु, तत्र उदाह्रियते हलस्य सूकरस्य वा पोत्रं नाम मुखमित्यर्थः। समीचीनं। कथयति तीतु त्राताथा सीसु सर्कसेषु च इति नेट् आर्धधातुकस्य इडवलादेः इत्यनेन प्रकृते इट् प्राप्तः, परन्तु न भवति इति। अतः अत्र पूञ्यधातुः पवनार्थकः, सः सेट् अस्ति। पूङ् पवनार्थकः गृहीतश्चेत् सोऽपि सेड् एव अस्ति, अतः इडागमः प्राप्तः भवति। तस्य तितु त्रातः इत्यादिना निषेधः भवति इति भावः। तर्हि पू ष्ट्रन् पूत्र सार्वधातुकार्धधातुकः इत्यनेन गुणः पोत्र विभक्तिकार्ये कृते नाम सुप्रत्ययः तस्य अमादेशे पूर्वरूपे च कृते पोत्रम् इति रूपं सिद्धं भवति। मुखम् इति च तस्य अर्थो भवति इति वयम् अत्र पठन्तः स्मः एव। मूले उक्तमेव खलु साक्षात्। अतः अस्तु, एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं पठामः। इत्र इति विधायकम्, इत्र इति प्रत्ययविधायकम् अग्रिमं सूत्रं भवति। तत्र सूत्रम् उच्यते, व्याख्याता इङ्गितं करोति अर्तिलूधु। मूले पश्यामश्चेत् अर्तिलूधु सुखानसाहचार इत्रः इति अस्ति। तत्र अर्तिलूधु सुखानसाहचारः इति प्रथमं पदं पञ्चमी विभक्तेः एकवचनान्तं भवति। इत्रः इति तु प्रथमान्तं पदं भवति। प्रथमे पदे समाहारद्वन्द्वः यः वर्तते तस्य विग्रहं व्याख्याता कथयति अर्ति लु धु सु खान साह चार येषां सप्तानां कति सन्ति? सप्त। सर्वेपि धातवः एव एते। एतेषां सप्तानां द्वन्द्वात् पञ्चमी विभक्तिः भवति इति भावः। सम्यक्। तर्हि एवम् अत्र उदाहरणेषु विशेषः नास्ति इति कृत्वा नोक्तम्। अतः साक्षात् मूले उदाहरणानि उच्यमानानि सन्ति। अर्ति अर्थात् ऋगतौ इति धातुः भवति खलु, तस्मात् इत्र इति प्रत्ययः। अतः धातोः गुणः अर् इत्र अरित्र। अपि च करणे इत्येतस्यापि अत्र अनुवर्तनं वर्तते। अयमपि करणे एव प्रत्ययः। अतः अरित्रं ऋच्छन्ति अनेन इति विग्रहः अत्र कर्तव्यः। सम्यक्। अग्रे सवित्रं, नैव, ततः पूर्वं लवित्रं
लुनन्ति अनेन लवित्रं धातोः गुणः इत्र प्रत्ययः, इत्र प्रत्यये धातोः गुणः। ततः धू इति अस्ति खलु, धू विनूनने, अतः धुवन्ति अनेन इति धुवित्रं धातोः इत्रे धातोः गुणः। सवित्रं सु इति अस्ति खलु, तत्र शु प्रेरणे धात्वादेशः स इति भवति। सु इत्र गुणः सार्वधातुकारधातुकयोः। सव ततः अवादेशः सवित्रम्, अवादेशः सर्वत्र। लवित्रं धुवित्रं लवित्रं सवित्रम् इत्यत्रापि। खनित्रं, खनन्ति अनेन इति खनित्रं, खनधातोः इत्र प्रत्ययः खनित्रं। पुनः सः धातुः अस्ति, शः मर्षणे इति भवति खलु, शोपदेशः, अतः सत्वं भवति। तत्र सः इत्र सहित्रं, सहन्ते अनेन इति सहित्रं। चरित्रं, चरन्ति अनेन इति चरित्रम् इति इमानि अत्र उदाहरणानि भवन्ति। इत्र इति प्रत्ययगतः अयं विशेषः भवति। यद्यपि एषु बहूनि उदाहरणानि अस्माभिः तत्र व्यवहारे प्रयुज्यन्ते। लवित्रं, खनित्रं, चरित्रं तु आधिक्येन प्रयुज्यते। अरित्रं तदेव, नाम गमनम् अथवा प्रापणं येन कुर्वन्ति, तत् करणभूतं किमपि भवितुम् अर्हति। सम्यक् इति अत्रत्यः विशेषः। अग्रे सूत्रमस्ति, तत् पठामः। पुवः संज्ञायाम् इति। तत्र पुवः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। पू इति धातुः। संज्ञायाम् इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। आहत्य द्वे पदे अस्मिन् सूत्रे भवतः अर्तिलूधूसु खनसहचर इत्रः इत्यतः इत्रः इत्यनुवर्तते। दाम्निषसु युजित्यादिसूत्रात् करणे इति अनुवर्तते। धातोः प्रत्ययः परश्च। एते च अधिकाराः अत्र सम्पद्यन्ते। व्याख्याता कथयति इत्रिति शेषः, इत्रिति इत्यस्य अनुवर्तनं भवति इति भावः। करणे इत्येव उदाह्रियते तत्र मूले। पुवः इत्रः नैव, किमुक्तं, पवित्रम् इति। व्याख्याता कथयति पूयते अनेन आज्यम् इति विग्रहः। पूयते अनेन नाम पवित्रं नाम अत्र आज्यस्य अत्र विशेषणम्। अतः इदं पवित्रं वर्तते, करणभूत आज्यार्थे इदं प्रयुज्यते इति भावः। सम्यक्। न आज्यार्थः नास्ति। पूयते अनेन आज्यं, मूले पश्यन्तु, येन आज्यम् उत्पूयते, आज्यस्य शुद्धीकरणं क्रियते। यच्च अनामिका वेष्टनं, तत्र व्याख्याता कथयन्नस्ति पश्यन्तु। तदाह येन आज्यम् इति मूले उक्तं खलु, येन आज्यम् उत्पूयते कथयति। पूयते आचमनोदकम्, आचमनोदकादिकं, नाम आचमनाय यद् उदकम् अनुष्ठानादिषु अथवा सन्ध्यावन्दनादिषु स्वीकुर्मः खलु, तत् पूयते नाम पवित्रीक्रियते अनेन इति विग्रहं मत्वा आह यच्चानामिकेति, यच्च अनामिका वेष्टनं कथयति। अनामिका उपकनिष्ठिकाङ्गुलिः, एवं खलु। अनामिकायां गृहीत्वा तत् कुशविशेषेण निर्मितं यत् पवित्रं भवति, तेन पवित्रेण वयं तत्र आज्यं नाम घृतं वा भवतु अथवा अनुष्ठानादिषु आचमनाय जलं वा भवतु, तस्य पवित्रीकरणं कुर्मः। यतः कुशनिर्मितं पवित्रम् एकप्रकारेण औषधविशेषभूतं भवति। तस्य जले वा अथवा तत्र घृते वा स्पर्शः यदि जायते तर्हि ते इतोपि
नाम दोषराहित्यं प्राप्नुवन्ति, विकारराहित्यं प्राप्नुवन्ति इति भावः। अतः तादृशेन येन उत्पूयते तत् पवित्रं भवति इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अन्तिमं सूत्रमवशिष्टमस्ति, तत् वयम् अग्रिमे पाठे पठिष्यामः। अपि च अग्रिमपाठपूर्वकम् एतद् पूर्वकृदन्तप्रकरणमपि अत्र सम्पन्नं भविष्यति। एवञ्च अधुना पूर्वकृदन्तप्रकरणस्यास्य 37 एष पाठः सम्पन्नतां गतः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तु त्रिपञ्चमाध्यायप्रतिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अयं तत्र 37 एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।